आसीत् आस्ताम् आसन् अधुना वृक्षः अस्ति। पूर्वम् अङ्गुरः आसीत् अधुना वृद्धः अस्ति। पूर्वं युवकः आसीत् अधुना दरिद्रः अस्ति। पूर्वं धनिकः आसीत् अधुना पण्डितः अस्ति। पूर्वं मन्दः आसीत् अधुना शान्तः अस्ति। पूर्वं क्रूरः आसीत् अधुना कृशः अस्ति। पूर्वं स्थूलः आसीत् अधुना वृद्धौ स्तः। पूर्वं बालकौ आस्ताम् अधुना धनिकौ स्तः। पूर्वं दरिद्रौ आस्ताम् अधुना स्थूलौ स्तः। पूर्वं कृशौ आस्ताम् अधुना क्रूरौ स्तः। पूर्वं शान्तौ आस्ताम् अधुना दुर्जनौ स्तः। पूर्वं सज्जनौ आस्ताम् अधुना सुन्दरौ स्तः। पूर्वं कुरूपौ आस्ताम् अधुना श्वेतकेशाः सन्ति। पूर्वं कृष्णकेशाः आसन् अधुना दन्ताः न सन्ति। पूर्वं दन्ताः आसन् अधुना फलानि पक्वानि सन्ति। पूर्वं फलानि अपक्वानि आसन् अधुना नायकाः सन्ति। पूर्वं नृपाः आसन् अधुना यानानि सन्ति। पूर्वं शकटाः आसन् अधुना राज्यानि 28 सन्ति। पूर्वं राज्यानि 25 आसन्। ॐ तत्सत्।